ओम नमः अथ कीलकम् ओम अस्य श्रीकीलकस्तोत्रस्य मन्त्रस्य सुवर्षिजी अनुष्ठुप्छन्दग श्रीमा सरस्वती देवता श्री जगदम्बा प्रीत्यर्थे सप्तशती पाठान्तत्वेन गते विनियोगः। ओम नमः चण्डिकायै मार्कण्डेय उवाच ओम विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयप्राप्तिनिमित्ताय नमः सोमार्धधारिणे सर्वमेतद्विजानीयान् मन्त्राणामधिकीलकं सोऽपि क्षेममाप्नोति सततं जाप्य तत्परः। सिद्धयन्ति उच्चाटनादीनि वस्तूनि सकलान्यपि एतेन सुतां देवी स्तोत्रमात्रेण सिद्ध्यति। न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येत सर्वमुच्चाटनादिकं समग्राण्यपि सिद्ध्यन्ति लोकशङ्कामिमाम् अरः। कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभं स्तोत्रं वैचण्डिकायास्तु तत्सदुक्तं सकारस्तर समाप्तिर्न च पुण्यस्य तां यथावन् नियन्त्रणां सोऽपि क्षेममवाप्नोति सर्वमेवं न संशयः। कृष्णायां वा चतुर्दश्याम् अष्टम्यां वा समाहितः। प्रतिगृह्णानि पाठ சரியா இருக்கப்பா ददाति प्रतिगृह्णानि न अन्यतैषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितं यो निष्कीलाध्यायेन नित्यं जपति संस्फुटं तत्सिद्धसद्गणस्तोऽपि गन्धर्वो जायते वने। न क्षयपदस्तस्य भयं क्वापि सजायते न अपमृत्युवशं याति मृतो मोक्षमवाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीत न कुर्वाणो विनश्यति न कुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पन्नम् इदं प्रारभ्यते बुधैः सौभाग्यादि च यत्किञ्चित् दृश्यते लल्नाजने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभं शनैस्तु जाप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुत्सकैः भवत्येव सभद्रापि तथा पारभ्यमेव तत् ऐश्वर्यं यत् प्रसादेन सौभाग्यम् आरोग्यसम्पदः शत्रुवाणी परोमोक्षः सूयते सा न किञ्जनीः इति दीर्घाकीलकस्तोत्रं सम्पूर्णं सर्वं जगदम्बार्पणमस्तु।